सीदन्तोऽन्तर्निमज्जज्जरकुरमुसलासैकते नाकनद्याः स्कन्दन्तः कन्दराळी कनकशिखरिणो मेखलासु स्खलन्तः दूरं दूर्वास्तलोत्कामरकतदृशदिस्तास्नवो यन्नयाताः पूष्णोऽस्वाः पूरयन्यस्तवदवतु स्तदवतूद्यवनैः नाग्रगोवः रथवर्णनम् पीनोरः प्रेरिताभ्रैश्चरमुखुरपुटाग्रस्थितैः प्रातरद्रा वा दीर्घाङ्गैरुदस्तो हरिभिरपगताः सङ्गनिःशब्दचक्रः उत्तानानोरुमूर्धा वनतिहठभवद्युप्रतीपप्रणामः प्राह्णे श्रेयो विदत्तां सवितुरवतरन्योमवीधिं रथो वः ध्वान्तौ गध्वंसदीक्षा विधि गुरुवहता प्राक्सहस्रं कराणाम् अर्यम्णायोगरीयः पदमतुलमुपानीयताच्छासनेन सस्रान्तानां नितान्तं भरमिव मरुतामक्षमाणां विसोढुं स्कन्दात् स्कन्दं व्रजिन्मो वृजिन विहतये भास्वतश्चन्दनोऽस्तु योक्त्रे भूतान् रथस्याग्रसितुमिव पुरोधन्तसूकान् दधानो द्वेधावस्ताम्बुवाहा वडिविहितबृहत्पक्षविक्षेपसोपः सावित्र्यः स्यन्दनोऽसो निरतिशयगतिर्प्रीणितानोरुरेणः क्षिपीयो वो गरित्मानिव हरतु हरिच्छाविधेयप्रचारः एकाहेनैव दीर्घां त्रिभुवनपदवीं लङ्घयन्यो लघिष्ठः पृष्ठे मेरोर्गरीयान् दलितमणिदृशत्पिंशन् शिरांसि विश्वस्येवोपरिष्टादपि च पुनरतस्तादिवास्नाग्निमूर्ध्नि भग्नस्याव्यात्स एवं दुरधिगमपरिस्पन्दनस्यन्दनो वः दोर्ध्वस्ताग्रग्रहाणि ध्वजपटपवनान्तोलितेन्दूनि दूरं राहो ग्रासाभिलाषादनुसरति पुनर्दत्तचक्रव्यधानि श्रान्ताश्चश्वासहेलाधुतविभूतधुनी निर्घरां भासि भद्रं देयासुर्वोदवीयो दिवि दिवसपते स्यन्दनप्रस्थितानि अक्षे रक्षां निबध्य प्रतिसरवलयैर्योजयन्त्यो युगाग्रं धूस्तम्भे दग्धधूपाः प्रहितसुमनसो गोचरे कूबरस्याचर्चां चक्रे ददज्झो मलयजरजसा सिद्ध वज्रस्त्रिसन्ध्यं वन्दन्ते यं जुमार्गे स नुदतु दुरितान्यं सुमत्स्यन्दनो वः उत्कीर्णः स्वर्णरेणो द्रुतखुरदलिता पार्श्वयोः सदस्वैरभ्रान्तचक्रक्रमनिखिलमिलन्निम्ना भरेणा मेरोर्मूर्धन्यघं वो विघटयतुरवेरेकवीधिरथस्य स्मोष्मो तक्ताम्बुरिक्तप्रकटितपुलिनोद्धूसरा स्वध्वनीव नन्तुं नाकालयानामनिशमुपयतां पद्धतिः पङ्क्तिरेव क्षोधो नक्षत्रराशेरकृशेरयमिळश्चक्रपिष्टस्य धूलिः हेषाह्रादो हरीणां शिरसिखरिधरी पूरयन्नेमिनादो यस्याव्यात्तीव्रभानो सदि विभुवि यथा व्यक्तचिह्नो रथो वः निस्पन्दानां विमानावळिविततदिवां देववृन्दारकाणां वृन्दैरानन्दसान्द्रो जममपि वहतां विन्दतां वन्दितुं नो मन्दाकिन्याममन्दपुलिनभृतिमुदं मन्दिरे मन्दिराभे मन्दारैर्मण्डितारं दधदरिदिनकृत्स्यन्दन स्तान्मुदे वः